शुरू हो गया माता जी। Yes Prabhuji, yes. अच्छा, लाइव दिख रहा है लेकिन वो मैसेज आया नहीं कि थिंग is recorded करके। Anyway, so now we will record Mukunda Mala Stotram. We have been recording the entire shlokas and in a group of 10 each, and today we will record the verses from sutra number 21 to 30. So Kulasekhara Alvar has composed Mukunda Mala Stotra. So let us start. You can just listen. आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहं मेधश्छेदफलानि पूर्तविधय सर्वं हुत उतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत् पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवः स नारायणः। Sutra number 22. Madan Parihar स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः। सूत्र 23. नाते धातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे गोविंदे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। Verse number 24. माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान्यदाख्यान जातम् मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान् मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। Verse 25. मज्जन्मन फलम् इदं मधुकैटभारे मत्प्रार्थनीय मत् अनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ। Verse 26. तत्त्वं ब्रुवाणानि परं परस्तान् मधुक्षरन्तीव मुदावहानि प्रवर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि। Sutra number 27. Namami Narayana पादपङ्कजं करोमि नारायण पूजनं सदा। वदामि नारायण नाम निर्मलम्। स्मरामि नारायण तत्त्वम् अव्ययम्। Verse 28. Srinath Narayana Vasudev Shri Krishna भक्त प्रिय चक्रपाणे श्री पद्मनाभाच्युत कैतभारे श्री राम पद्माक्ष हरे मुरारे। Verse 29. Anant Vaikuntha Mukund Krishna Govind Damodar माधवेति वक्तुं समर्थोऽपि न वक्ति क्वचित् अहो जनानां व्यसनाभिमुख्यम्। Verse number 30. भक्तापाय भुजंग गारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चाटकाम्बुदमणि सौन्दर्य मुद्रामणिः यक्कान्तमणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे।